ఓం శ్రీమాత్రే నమః. దేవీనారాయణం దశకం 22. శ్రియః పతిర్గోములమోత్ర నందిని అస్తప్రభో గోపకులే విషణ్ణః కృష్ణాభిదో వత్సబకాదిభీతో రుదన్ సదా దేవి నినాయ బాల్యం హయ్యంఘవీనం మధితం పయశ్చ गोपैर्विलज्जः सततं ययाचे स चाम्बया घोरसचौर्यचुञ्चुः उलूखले पाशवरेण बद्धः वनेषु भीमातपशुष्कगात्रो गाश्चारयन् कण्टकविद्धपादः वन्याम्भुपायी फलमूलभक्षी दिने दिने ग्लानिमवाप कृष्णः दैवेन मुक्तः स च गोपदास्याद् अक्रूरनीतो मधुरां प्रविष्टः कंसं निहत्यापि हताभिलाषः तत्रोग्रसेनस्य बभूव दासः दृष्ट्वा जरासन्धचमूं भयेन स बन्धुमित्रो मधुरां विहाय धावन् कदाचित् बहुदुर्गमार्तः सद्वारकाद्वीपपुरं विवेश स रुक्मिणीं जाम्बवती च भामां कन्यस्तथा द्व्यष्टसहस्रमान्यः समुद्वहन् सस्मितनर्मलापः क्रीडामृगोऽभूत् सततं वधूनां सदस्युवृत्तिस्त्रिदवाजहार भामानियुक्तः सुरपारिजातं सत्याचतं घोवृषवत्सरोषं बद्ध्वा तरोधोर्वचसा अभ्यषिञ्चत् श्रीनारदायाति धये तया सा दत्तोऽधमुक्तो मुनिना च नीतः ततस्तयास्मै कनकं प्रदाय पुनर्गृहीतस्त्रवयापमौनम् सूतिगृहाद्भीष्मकजासुते सा प्रद्युम्ननाम्नीश्वरि शम्भरेण हृदे शिशो नर्मधिताभिमाना उच्चैरुधं स्वां शरणं प्रपन्नः पुत्रार्थिनीं जाम्बवतीम् अपुत्रां सतोषयिष्यन्नुपमन्युशिष्यः मुण्डी च दण्डी च शिवस्य शैले मन्त्रं जपन् घोरतपश्चकार वरेण भर्गस्य दशात्मजान्सा प्रासूत सर्वादयिताश्च शौरेः तथैव लब्ध्वा ससुतायुतानि